भोडभोडभाभ्रातेभ्यो भ्रातपतिभ्यश्च भोडभोडभागणेभ्यो गणपतिभ्यश्च भोडभोडभावरूपेभ्यो विश्वरूपेभ्यश्च भोडभोडभान् क्षुल्लकेभ्यश्च भोडभोडभारथिभ्यो रथेभ्यश्च भोडभोडभारथेभ्यो रथपतिभ्यश्च सेनाभ्यः सेनानिभ्यश्च भोडभोडभः क्षत्रुभ्यः सङ्ग्रहेतृभ्यश्च भोडभोडभस्तक्षभ्यो भ्यश्च भोडभोडभः कुलालेभ्यः कर्मारेभ्यश्च भोडभोडभः पुञ्जिष्टेभ्यो ऋषादेभ्यश्च भोडभोडभः भोडभोडभामृगदेभ्यश्वरिभ्यश्च भोडभोडभश्वभ्यश्वाडभाभवाच च रुद्र उग्राज च भीमाज च स्वाहा नमो हन्त्रे च हरीजसे च स्वाहा नमः साराज स्वाहा नमः शङ्कराज च पजस्कराज च स्वाहा नमस्तीर्थ्याज च कूल्याज च स्वाहा